अथ यन्त्रोद्धारकहनुमत्स्तोत्रं नमामि मामिधूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वत्र नानारत्नसमायुक्त नानारत्नसमायुक्तकुण्डलादिविभूषितं सर्वदाभीष्टदातारम् सतां वै दृढमाहवे वा चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्ये पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं ह्यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेऽभीष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षिजगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवम् इति श्रीव्यासतीर्थविरचितम् स्तोत्रं सम्पूर्णं। नमामि दूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिवारणं कुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वैदृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाबोधितरङ्गस्य वातेन परिशोभिते दे। नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चखाद्यैश्च शक्तितः भजामि श्रीहनुमन्तम् हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यपठे पठे स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभतेभीष्टं षण्मासाभ्यन्तरे कलो पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षि जगत्पतिः यः करोत्यत्र सन्देहं स याति नरकं ध्रुवं नमामि धूतं रामस्य सुखदं च सुरद्रुमं पीनवृत्तमहाबाहुम् सर्वशत्रुनिवारणं नानारत्नसमायुक्तकुण्डलादिविभूषितं सर्वदाभीष्टदातारं सतां वै दृढमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्य गिरौ सदा तुङ्गाबोधितरङ्गस्य वातेन परिशोभिते नानादेशगतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यैः पञ्चकाद्यैश्च शक्तितः भजामि श्रीहनुमन्तं हेमकान्तिसमप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिदानतः त्रिवारं ह्य नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते विष्टं षण्मासाभ्यन्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु सन्देहो हरिः साक्षिजगत्पतिः यः करोत्यत्र सन्देह स याति नरकं ध्रुवम् इति श्रीव्यासतीर्थविरचितं हनुमत्स्तोत्रं सम्पूर्णम्